नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् 49 सर्गः। सीतापहरणम्। सीताया वचनं श्रुत्वा दशग्रीवः प्रतापवान् हस्ते हस्तं समाहत्य चकार सुमहद्वपुः समैथिलीं पुनर्वाक्यं बभाषे वाक्यकोविदः। नोन्मत्तया श्रुतौ मन्ये मम वीर्यपराक्रमौ उद्वहेयं भुजाभ्यां तु मेदिनीमम्बरे स्थितः। आपिबेयं समुद्रं च हन्या मृत्युं रणे स्थितः। अर्कं वृन्त्यां शरैस्तीक्ष्णैः निर्बिन्त्यां हिमहीतलं कामरूपिणमुन्मत्ते पश्य मां कामदम्पतिम्। एवमुक्तवतस्तस्य रावणस्य शिखिप्रभे कृतस्य हरिपर्यन्ते रक्ते नेत्रे बभूवतुः। सद्य सौम्यं परित्यज्य भिक्षुरूपं स रावणः स्वं रूपं कालरूपाभं बेजे वैश्रवणानुजः। संरक्तनयनः श्रीमान् स्तप्तकाञ्चनभूषणः क्रोधेन महताविष्टः नीलजीमूतसन्निभः। दशाश्यो 20 भुजः बभूव क्षणदाचरः सपरिव्राजकच्छद्म महाकायो विहाय तत्। प्रतिपेदे स्वकं रूपं रावणो राक्षसादिभः संरक्तनयनक्रोधात् जीमूतनिचयप्रभः। रक्ताम्बरतस्तस्थौ स्त्रीरत्नं प्रेक्ष्य मैथिलीं सीतामसितकेशान्तां भास्करस्य प्रभामिव वसनाभरणोपेदां मैथिलीं रावणो ब्रवीत्। 3 लोकेषु विख्यातं यदि भर्तारमिच्छसि मामाश्रय वरारोहे तवाहं सदृशः पदिः। मां भजस्व चिराय त्वम् अहं श्लाघ्यपतिस्तव। नैव चाकं क्वचित् भद्रे करिष्ये तव विप्रियं। त्यज्यता मानुषो भावः मयि भावप्रणीयतां। राज्याच्युतमसिद्धार्थं रामं परिमितायुषम्। कैर्गुणैरनुरक्तासि मूढे पण्डितमानिनि। यस्त्रिया वचनात् राज्यं विहाय स सुहृज्जनम्। अस्मिन् व्यालानुचरिते वने वसति दुर्मतिः। इत्युक्त्वा मैथिलीं वाक्यं प्रियार्हां प्रियवादिनीम् अभिगम्य सुदुष्टात्मा राक्षसः काममोहितः। जग्राह रावणः सीतां बुदक्के रोहिणीमिव वामेन सीतां पद्माक्षीं मूर्धजेषुकरेण सह। ऊर्वोस्तु दक्षिणेनैव परिजग्राह पाणिना तं दृष्ट्वा गिरिशृङ्गाभं धिष्णदंष्ट्रं महाभुजं। प्राद्रवन् गिरिसङ्गाशं भयार्ता वनदेवताः स च मायामयो दिव्यः करयुक्तकरस्वनः। प्रत्यदृश्यत हेमाङ्कः रावणस्य महारथः ततस्तां परुषैर्वाक्यैः भत्सयन् स महास्वनः। अङ्केनादाय वैदेहीं रथमारोपयत्तदा सा गृहीता विचुक्रोश रावणेन यशस्विनी। रामेति सीता दुःखार्ता रामं दूरगतं वने तामकामां स कामार्तः पन्नगेन्द्रवधूमिव विवेष्टमानामादाय उत्पपादाद रावणः। ततः सा राक्षसेन्द्रेण क्रियमाणा विहाय सा वृषं चुक्रोशमत्तेव भ्रान्तचित्तायतातुरा। हा लक्ष्मण महाभागः गुरुचित्तप्रसादः ह्रियमाणां न जानीषे रक्षसा माममर्षिणा। जीवितं सुखमर्तां च
धर्महेतो परित्यजन् ह्रियमाणामधर्मेण मां राघव न पश्यसि ननु नामा विनीतानां विनेतासि परन्तप कथमेवं विदं पापं न त्वं शातिहि रावणं ननु सत्यो विनीतस्य दृश्यते कर्मणः फलं कालोऽव्यङ्गी भवत्यत्र सस्यानामिव भक्तये सकर्म कृतवानेतत् कालोपहदचेतनः जीवितान्तकरं घोरं रामद्व्यसनमाप्नुहि हन्तेदानीं सकामास्तु कैकेयी सह बान्धवैः क्रिये यद्धर्मकामस्य धर्मपत्नी यशस्विनः आमन्त्रये जनस्थाने कर्णिकारान् सुपुष्पितान् क्षिप्रं रामाय शंसध्वं सीतां हरति रावणः माल्यवन्तं शिखरिणं वन्दे प्रस्रवणं गिरिं क्षिप्रं रामाय शंसत्वं सीतां हरति रावणः हंसकारण्डवाकीर्णां वन्दे गोदावरीं नदीं क्षिप्रं रामाय शंसत्वं सीतां हरति रावणः दैवतानि च यान्यस्मिन् वने विविधपादपे नमस्करोम्यहं तेभ्यः बर्दुशंसत मां हृतां यानि कानिचिदप्यत्र सद्वानि निवसन्त्युत सर्वाणि शरणं यामि मृगपक्षिगणानपि क्रियमाणां प्रियां भर्तुः प्राणेभ्यो विगरीयसी विवशापहृता सीता रावणेनेति शंसत विदित्वा मां महाबाहुः अमुत्राभिमहाबलः आनेष्यति पराक्रम्य वैवस्वतकृतामपि सा तदा करुणावाचः विलपन्ती सुदुःखिता वनस्पतिगतं गृत्रं ददर्शायतलोचना सा तमुद्वीक्ष्य शुश्रोणि रावणस्य वशं गतां समाग्रन्दद्भयपरां दुःखोपहतया गिरा जटायो पश्यमामर्य क्रियमाणामनाथवन् अनेन राक्षसेन्द्रेण करुणं पापकर्मणा नैष वारयितुं शक्यः तव क्रूरो निशाचरः सत्त्ववाञ्छितकाशी च सायुधश्चैव दुर्मतिः रामाय तु यथा तत्त्वं जटायुहरणं मम लक्ष्मणाय च तत्सर्वम् आख्यातव्यमशेषतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे सीतापहरणं नाम 49 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।